श्रीगणेशाय नमः। ॐ सं सरस्वत्यै नमः। ॐ श्रीगुरुभ्यो नमः। श्रीकुलदेवतायै नमः। कीलकस्तोत्रम्। ऋषिरुवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयां मन्त्राणामभिकीलकम् सोऽपि क्षेममवाप्नोति सततं जप्य तत्परः सिद्ध्यन्त उच्चाडनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यते न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत् सर्वमुच्चाडनादिकं समग्राणपि सिद्ध्यन्ति लोकशङ्काम् इमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यं चकारस समाप्तिर्न च पुण्यस्य तां यथा वन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्किलां विदायैनां नित्यं जपति संस्फुटः स सिद्धः स गणसोऽपि गन्धर्वो जायते वने न चैवाप्यडतस्तस्य भयं क्वापीह जायते नाल्पमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यते ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिपरो मोक्षः स्तूयते सा न किं जनैः इति कीलकस्तोत्रम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते।